द्वादशस्कन्धः अथ सप्तमोऽध्यायः 7th chapter from sloka 1. सूत उवाच उवाच सूत उवाच अथर्ववित्सु मन्तुश्च शिष्यमध्यापयत्स्वकाम् अथर्ववित्सु मन्दुश्च शिष्यमध्यापयत्स्वकाम् अथर्ववित्सु मन्दुश्च शिष्यमध्यापयत्स्वकाम् संहितां सोऽपि पथ्याय वेददर्शाय च उक्तवान् संविदां सोऽपि पत्याय वेददर्शाय चोक्तवान् संविदां सोऽपि पत्याय वेददर्शाय चोक्तवान् सूत उवाच अधर्विवित्सु मन्दुश्च शिष्यमध्यापयत्स्वकाम् संविदां सोऽपि पत्याय वेददर्शाय चोक्तवान् शौक्लाय निर्ब्रह्म बलिः अशः पिप्पलायनिः वेददर्शस्य शिष्यास्ते पत्यशिष्यानथो शृणु कुमुदः शुनको ब्रह्मन् जाजलिश्चाप्यथर्ववित् कुमुदः शुनको ब्रह्मन् जाजलिश्चाद्यधर्मविदे कुमुदः शुनको ब्रह्मन् जाजलिश्चाप्यधर्मविदे बभ्रुः शिष्योऽथाङ्गिरसः सैन्धवायन एव च बभ्रुशिष्योदाङ्गिरसः सैन्धवायन एव च बभ्रुशिष्योदाङ्गिरसः सैन्धवायन एव च कुमुदः अधीयेतां संहिते द्वे सावर्ण्याध्यास्तथा परे अधीयेतां संविदे त्वे सावर्ण्यात्यास्तदा परे अधीयेतां संविदे त्वे सावर्ण्यात्यास्तदा परे कुमुदः शुनको ब्रह्मन् याजलिश्चाप्यदर्वविदे बभ्रुः शिष्योदाङ्गिरसः सैन्धवायन एव च अधीयेतां संविदे त्वे सावर्यात्यास्तदा परे नक्षत्रकल्पः शान्तिश्च कश्यपाङ्गिरसादयः एते आथर्वणाचार्याः शृणु पौराणिकान् मुने त्रय्यारुणिः कश्यपश्च सावर्णिः अकृतव्रणः त्वय्यारुणिः पश्यश्च सावर्णिरकृतवृणः सय्यारुणिः पश्यश्च
कश्यपश्च त्रय्यारुणि कश्यपश्च त्रय्यारुणि कश्यपश्च सावर्णिरकृतवृणः त्रय्यारुणि कश्यपश्च सावर्णिरकृतवृणः वैशम्पायनः रीतौ षड्वैः पौराणिका इमे वैशम्पायनहारीतौ षट्वै पौराणिका इमे वैशम्पायनहारीतौ षट्वै पौराणिका इमे त्रय्यारुणि कश्यपश्च सावर्णिरकृतवृणः वैशम्पायनहारीतौ षट्वै पौराणिका इमे अधीयन्तव्यासशिष्यात् संहितामत्पितुर्मुखात् एकैकामहमेतेषां शिष्यः सर्वाः समध्यगाम् कश्यपोऽहं च सावर्णी रामशिष्यो कृतव्रणः कश्यपोऽहं च सावर्णी रामशिष्यो कृतव्रणः अहं च सावर्णी रामशिष्यो कृतवृणः अधीमहि व्यासशिष्यात् चतस्रो मूलसंहिताः अधीमहि व्यासशिष्यादे चतस्रो मूलसंहिताः अधीमहि व्यासशिष्यादे चतस्रो मूलसंहिताः कश्यपोऽहं च सावर्णी रामशिष्यो कृतवृणः अधीमहि व्यासशिष्यादे चतस्रो मूलसंहिताः पुराणलक्षणं ब्रह्मर्षिभिर्निरूपितम् शृणुष्व बुद्धिमाश्रित्य वेदशास्त्रानुसारतः सर्गोऽस्याथ विसर्गश्च वृत्तिरक्षान्तराणि च सर्गो स्यादविसर्गश्च वृत्तिरक्षान्तराणि च सर्गो स्यादविसर्गश्च वृत्तो रक्षान्तराणि च वंशो वंशानुचरितं संस्थाहेतुरपाश्रयः वंशो वंशानुचरितं संस्थाहेतुरपाश्रयः वंशो वंशानुचरितं संस्थाहेतुरपाश्रयः सर्गो स्यादविसर्गश्च वृत्तिरक्षान्तराणि च वंशो वंशानुचरितं
संस्थायेतुरपाश्रयः दशभिर्लक्षणैर्युक्तम् पुराणं तद्विदो विदुः केचित् पञ्चविधं ब्रह्मन् महदल्पव्यवस्थया अव्याकृतगुणक्षोभात् महतः त्रिवृतोऽहमः अव्याकृतगुणक्षोभान् मगधः त्रिवृदोः समः अव्याकृतगुणक्षोभान् मगधः त्रिवृदोऽहमः भूतमात्रेन्द्रियार्थानां सम्भवः सर्ग उच्यते भूतमात्रेन्द्रियार्थानां सम्भवः सर्ग उच्यते भूतमात्रेन्द्रियार्थानां सम्भवः सर्ग उच्यते अव्याकृतगुणक्षोभान् मगधस्त्रिवृदोऽहमः भूतमात्रेन्द्रियार्थानां सम्भवः सर्ग उच्यते पुरुषानुगृहीतानाम् एतेषां वासनामयः विसर्गोऽयं समाहारः बीजात् बीजं चराचरम् विसर्गोऽयं समाहारः बीजात् बीजं चराचरम् पुरुषान् गृहीतानाम् एतेषां वासनामयः विसर्गोऽयं समाहारः बीजात् बीजं चराचरम् वृद्धिर्भूतानि भूतानां चराणाम् अचराणि च वृत्तिर्भूतानि भूतानां चराणामचराणि च वृत्तिर्भूतानि भूतानां चराणामचराणि च ऋतास्वेन नृणां तत्र कामान् चोदयात् धनयापि वा कृदास्वेन नृणां तत्र कामान् चोदनयापि त्वा कृदास्वेन नृणां तत्र कामाच्चोदनयापि वा वृत्तिर्भूतानि भूतानां चराणामचराणि च कृदास्वेन नृणां तत्र कामाच्चोदनयापि वा रक्षाच्युतावतारेह विश्वस्यानुयुगे युगे रक्षाच्युतावतारेह विश्वस्यानुयुगे युगे तिर्यन्मर्त्यर्षि देवेषु हन्यन्ते यैस्त्रियी द्विषः Amen.
मन्वन्तरं मनुर्देवा मनुपुत्राः सुरेश्वरः मन्वन्तरं मनुर्देवा मनुपुत्राः सुरेश्वरः मन्वन्तरं मनुर्देवा मनुपुत्राः सुरेश्वरः ऋषयो अंशावतारश्च हरेः षड्विधमुच्यते विषयोम् अंशावतारश्च हरे षट्विधमुच्यते ऋषयो अंशावतारश्च हरे षट्विधमुच्यते मन्वन्तरं मनुर्देवा मनुपुत्राः सुरेश्वरः ऋषयो वंशावतारश्च हरे षट्विधमुच्यते राज्ञा ब्रह्म प्रसूतानां वंशस्त्रैकालिकोऽन्वयः वंशस्त्रैकालिकोऽन्वयः राज्ञां ब्रह्मप्रसूतानां वंशस्त्रैकालिकोऽन्वयः वंशानुचरितं तेषां वृत्तं वंशधराश्च ये वंशानुचरितं तेषां वृत्तं वंशधराश्च ये राज्ञां ब्रह्मप्रसूतानां वंशस्त्रैकालिकोऽन्वयः वंशानुचरितं तेषां वृत्तं वंशधराश्च ये नैमित्तिकः प्राकृतिको नित्य आत्यन्तिको लयः नैमित्तिक प्राकृतिको नित्यात्यन्तिको लयः नैमित्तिक प्राकृतिको नित्यात्यन्तिको लयः संस्थेति कविभिः प्रोक्ता चतुर्धास्य स्वभावतः संस्थेति कविभिः प्रोक्ता चतुर्धास्य स्वभावतः संस्थेति कविभिः प्रोक्ता चतुर्धास्य स्वभावतः नैमित्तिक प्राकृतिको नित्यात्यन्तिको लयः संस्थिति कविभिः प्रोक्ता चतुर्थस्य स्वभावतः हेतुर्जीवोऽस्य सर्गादेः अविद्या कर्मकारकः हेतुर्जीवोऽस्य सर्गादेः अविद्या कर्मकारकः हेतुर्जीवोऽस्य सर्गादेः अविद्या कर्मकारकः यं चानुशयिनं प्राहुः अव्याकृतमुता परे यं चानुशयिनं प्राहुः अव्याकृतमुता परे यं चानुशयिनं प्राहुः अव्याकृतमुता परे हेतुर्जीवोऽस्य सर्गादेः अविद्या कर्मकारकः यं चानुशयिनं प्राहुः अव्याकृतमुता परे यतिरेकान्वयो यस्य जाग्रत् स्वप्न सुषुप्तिषु यदिरेकान्वयो यस्य जाग्रत् स्वप्न सुषुप्तिषु यदिरेकान्वयो यस्य जाग्रत् स्वप्न सुषुप्तिषु मायामयेषु तद्ब्रह्म जीववृत्तिषु अपाश्रयः मायामयेषु तद्ब्रह्म जीववृत्तिषु अपाश्रयः मायामयेषु तद्ब्रह्म जीववृत्तिषु अपाश्रयः यदिरेकान्वयो यस्य जाग्रत् स्वप्न सुषुप्तिषु
मायामयेषु तद्ब्रह्म जीववृत्तिषु अपाश्रयः पदार्थेषु यथा द्रव्यम् सन्मात्रं रूपनामसु ईजादि पञ्चतन्त्रासु ह्यवस्थासु युतायुतम् विरमेत यदा चित्तम् हित्वा वृत्तित्रयं स्वयम् विरमेद यदा चित्तम् हित्वा वृत्तित्रयं स्वयं विरमेद यदा चित्तम् हित्वा वृत्तित्रयं स्वयं योगेन वाददात्मानं वेदेहायादिवर्तते योगेन वा यदा आत्मानं वेदेहाया निवर्तते योगेन वाददात्मानं योगेन वा तदात्मानं वेदेहाया निवर्तते योगेन वा यदात्मानं वेदेहाया निवर्तते विरमेद यदा चित्तं हित्वा वृत्तित्रयं स्वयं योगेन वा तदात्मानं वेदेहाया निवर्तते एवं लक्षणलक्ष्यानि पुराणानि पुराविदः मुनयः अष्टादश प्राहुः क्षुल्लकानि महान्ति च ब्राह्मं पाद्मं वैष्णवं च शैवं लैङ्गं सगारुडम् ब्राह्मं पात्मं वैष्णवं च शैवं लैङ्गं सगारुडम् ब्राह्मं पात्मं वैष्णवं च शैवं लैङ्गं सगारुडम् नारदेयं भागवतम् आग्नेयं स्कान्दसंहितम् नारदीयं भागवतम् आग्नेयं स्कान्दसंहितम् नारदीयं भागवतम् आग्नेयं स्कान्दसंहितम् ब्राह्मं पात्मं वैष्णवं च शैवं लैङ्गं सगारुडम् नारदीयं भागवतम् आग्नेयं स्कान्दसंहितम् भविष्यं ब्रह्म वैवर्तम् मार्कण्डेयं स वामनम् वाराहं मात्स्यं कौर्मं च ब्रह्माण्डाख्यम् इति त्रिषट् ब्रह्माण्डाख्यम्
समाख्यातं शाखा प्रणयनं मुनेः ब्रह्मण्यदं समाख्यातं शाखा प्रणयनं मुनेः ब्रह्मण्यदं समाख्यातं शाखा प्रणयनं मुनेः शिष्य प्रशिष्यानां ब्रह्म तेजो विवर्धनम् शिष्य प्रशिष्यानां ब्रह्मतेजो विवर्धनम् शिष्य प्रशिष्यानां ब्रह्मतेजो विवर्धनम् ब्रह्मनिदं समाख्यातं शाखा प्रणयनं मुनेः शिष्य प्रशिष्यानां ब्रह्मतेजो विवर्धनम् इति इति श्रीमद् श्रीमद् भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे सप्तमोऽध्यायः इति श्री श्रीमद् हरये नमः हरये नमः श्री हरये नमः श्री हरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।